अथ नरसिंहनखस्तुतिः। पान्त्वस्मान् पुरुहूतवैरिबलवन्मातङ्गमाद्यद्घटा कुम्भोच्चाद्रिविपाटनाधिकपटुप्रत्येकवज्रायिताः श्रीमत्कण्ठीरवास्य प्रततसुनखरादारितारातिदूर प्रध्वस्तध्वान्तशान्तप्रविततमनसा भाविता नाकिवृन्दैः लक्ष्मीकान्तसमन्ततो विकलयन्नैवेशितुस्ते समम् पश्याम्युत्तमवस्तु दूरतरतोपास्तं रसो योष्टमः यद्रोषोत्करदक्षनेत्रकुटिलप्रान्तोत्थिताग्निस्फुरत् खद्योतोपमविस्फुलिङ्गभसिता ब्रह्मेश शक्रोत्कराः। इति श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिता श्रीनरसिंहनखस्तुतिः। अथ श्रीहरिवायुस्तुतिः। श्रीमद्विष्ण्वङ्घ्रिनिष्ठातिगुणगुरुतमः श्रीमदानन्दतीर्थ त्रैलोक्याचार्यपादोज्ज्वलजलजलसत्पांसवोऽस्मान् पुनन्तु। वाचां यत्र प्रणेत्री त्रिभुवनमहिता शारदा शारदेन्दु ज्योत्स्ना भद्रस्मितश्रीधवलितककुभा प्रेमभारं बभार उत्कण्ठा कुण्ठकोलाहलजवविदिताजस्रसेवानुवृद्ध प्राज्ञात्मज्ञानधूतान्धतमससुमनो मौलिरत्नावलीनाम् भक्त्युद्रेकावगाढप्रघटनसघटात्कारसङ्घृष्यमाण प्रान्तप्राग्र्याङ्घ्रिपीठोत्थितकनकरजः पिञ्जरारञ्जिताशाः जन्माधिव्याध्युपाधिप्रतिहतिविरहप्रापकाणाम् गुणानाम् अग्र्याणामर्पकाणाम् चिरमुदितचिदानन्दसन्दोहदानाम् एतेषामेष दोषप्रमुषितमनसाम् द्वेषिणाम् दूषकाणाम् दैत्यानामार्तिमन्धे तमसि विदधताम् संस्तवेनास्मि शक्तः। अस्याविष्कर्तुकामम् कलिमलकलुषेऽस्मिञ्जने ज्ञानमार्गम् वन्द्यम् चन्द्रेन्द्ररुद्रद्युमणिफणिवयो नायकाद्यैरिहाद्य मध्वाख्यम् मन्त्रसिद्धम् किमुत कृतवतो मारुतस्यावतारम् पातारम् पारमेष्ठ्यम् पदमपविपदः प्राप्तुरापन्नपुंसाम् उद्यद्विद्युत्प्रचण्डाम् निजरुचिनिकरव्याप्तलोकावकाशो बिभ्रद्भीमो भुजेयोऽभ्युदितदिनकराभाङ्गदाढ्यप्रकाण्डे वीर्योद्धार्याम् गदाग्र्यामयमिह सुमतिम् वायुदेवो विदध्यात्। अध्यात्मज्ञाननेता यतिवरमहितो भूमिभूषामणिर्मे संसारोत्तापनित्योपशमदसदयस्नेहः साम्बुपूर प्रोद्यद्विद्यानवद्यद्युतिमणिकिरणश्रेणिसम्पूरिताशः श्रीवत्साङ्काधिवासोचिततरसरलः श्रीमदानन्दतीर्थ क्षीराम्भोधिर्विभिन्द्याद्भवदनभिमतम् भूरि मे भूतिहेतुः मूर्धन्येषोऽञ्जलिर्मे दृढतरमिहते बध्यते बन्धपाश क्षेत्रे दात्रे सुखानाम् भजति भुवि भविष्यद्विधात्रेद्युभर्त्रे अत्यन्तम् सन्ततम् त्वम् प्रदिशपदयुगे हन्त सन्तापभाजाम् अस्माकम् भक्तिमेकाम् भगवतौ तते माधवस्याथवायोः साभ्रोष्णाभीषु शुभ्रप्रभमभयनभो भूरि भूभृद्विभूति। भ्राजिष्णुर्भूर्भूणाम् भवनमपि विभो भेदि बभ्रे बभूवे। येन भ्रूविभ्रमस्ते भ्रमयतु सुभृशम् बभ्रुवद्दुर्भृताशान् भ्रान्तिर्भेदावभासस्त्विति भयमभिभूः भोक्षतो मायि भिक्षून्। ये मुम् भावम् भजन्ते सुरमुखसुजनाराधितम् ते तृतीयम् भासन्ते भासुरैस्ते सहचरचलितैश्चामरैश्चारुवेषाः। वैकुण्ठे कण्ठलग्नस्थिरशुचिविलसत्कान्तितारुण्यलीला लावण्या पूर्णकान्ता कुचभरसुलभाश्लेषसम्मोदसान्द्राः। आनन्दान्मन्दमन्दा ददति हि मरुतः कुन्दमन्दारनन्द्या वर्तामोदान् दधाना मृदुपदमुदितोद्गीतकैः सुन्दरीणाम्। वृन्दैरावन्द्यमुक्तेन्द्वहिमगुमदनाहीन्द्रदेवेन्द्रसेव्ये मौकुन्दे मन्दिरेऽस्मिन्नविरतमुदयन्मोदिनाम् देवदेव। उत्तप्तात्युत्कटत्विट्प्रकटकटकटध्वानसङ्घट्टनोद्यत् विद्युद्व्यूढस्फुलिङ्गप्रकरविकिरणोत्क्वाथिते बाधिताङ्गान्। उद्गाढम् पात्यमाना तमसि तत इतः किङ्करैः पङ्किलेते पङ्क्तिर्ग्राव्णाम् गरिम्णा ग्लपयति हि भवद्वेषिणो विद्वदाद्य। अस्मिन्नस्मद्गुरूणाम् हरिचरणचिरध्यानसन्मङ्गलानाम् युष्माकम् पार्श्वभूमिम् धृतरणरणिकस्वर्गिसेव्याम् प्रपन्नः। यस्तु दास्ते स आस्तेऽधिभवमसुलभक्लेशनिर्मोकमस्त प्रायानन्दम् कथञ्चिन्न वसति सततम् पञ्चकष्टेति कष्टे। क्षुत्क्षामान् रूक्षरक्षोरदखरनखरक्षुण्णविक्षोभिताक्षान् आमग्नानन्धकूपे क्षुरमुखमुखरैः पक्षिभिर्वीक्षताङ्गान्। पूयासृङ्मूत्रविष्ठा कृमिकुलकलिले तत्क्षणाक्षिप्तशक्त्याद्यस्त्रव्रातार्दितांस्त्वद्विष उपजिहते वज्रकल्पाजलोकाः। मातर्मे मातरिष्वन् पितरतुलगुरो भ्रातरिष्टाप्तबन्धो स्वामिन् सर्वान्तरात्मन्नजरजरयितर्जन्ममृत्यामयानाम्। गोविन्दे देहि भक्तिम् भवति च भगवन्नूर्जिताम् निर्निमित्ताम् निर्व्याजाम् निश्चलाम् सद्गुणगणबृहतीम् शाश्वतीमाशुदेव। विष्णोरत्युत्तमत्वादखिलगुणगणैस्तत्र भक्तिम् गरिष्ठाम् संश्लिष्टे श्रीधराभ्याममुमथ परिवारात्मना सेवकेषु। यः सन्धत्ते विरिञ्चि श्वसनविहगपानन्त रुद्रेन्द्रपूर्वेष्वाध्यायंस्तारतम्यम् स्फुटमवति सदा वायुरस्मद्गुरुस्तम्। तत्त्वज्ञान्मुक्तिभाजः सुखयसि हि गुरो योग्यता तारतम्यादाधत्से मिश्रबुद्धिंस्त्रिदिव निरयभूगोचरान्नित्यबद्धान्। तामिस्रान्धादिकाख्ये तमसि सुबहुलम् दुःखयस्यन्यथाज्ञान् विष्णोराज्ञाभिरित्थम् श्रुतिशतमितिहासादि चाकर्णयामः। वन्देऽहं तं हनूमानिति महितमहापौरुषो बाहुशाली ख्यातस्ते ग्र्योऽवतारः सहित इह बहुब्रह्मचर्यादिधर्मैः सस्नेहानां सहस्वानहरहरहितं निर्दहन् देहभाजाम् अम्हो मोहापहो यस्पृहयति महतीं भक्तिमद्यापि रामे। प्राक्पञ्चाशत्सहस्रैर्व्यवहितममितं योजनैः पर्वतं त्वम्। यावत् सञ्जीवनाद्यौषधनिधिमधिकप्राणलङ्कामनैषीः। अद्राक्षीदुत्पतन्तं ततौत गिरिमुत्पाटयन्तं गृहीत्वा यान्तं खे राघवाङ्घ्रौ प्रणतमपि तदैकक्षणे त्वां हि लोकः। क्षिप्तः पश्चात् सलीलं शतमतुलमते योजनानां स उच्चः। तावद्विस्तारवांश्चाप्युपललवैव व्यग्रबुद्ध्या त्वयातः। स्वस्वस्थानस्थितातिस्थिरशकलशिलाजालसंश्लेषनष्ट छेदाङ्कः प्रागिवाभूत् कपिवरवपुषस्ते नमः कौशलाय। दृष्ट्वा दुष्टाधिपोरस्फुटितकनकसद्वर्मघृष्टास्थिकूटम् निष्पिष्टम् हाटकाद्रिप्रकटतटतटाकातिशङ्कोजनोऽभूत्। येनाजौ रावणारिप्रियनटनपटुर्मुष्टिरिष्टम् प्रदेष्टुम् किं नेष्टे मे सतेष्टा पदकटकतटित्कोटिभामृष्टकाष्ठः। देव्यादेशप्रणीतिद्रुहिणहरवरावध्यरक्षो विघाता द्यासेव्योऽद्यद्दयार्द्रः सह भुजमकरोद्रामनामा मुकुन्दः। दुष्प्रापे पारमेष्ठ्ये करतलमतुलम् मूर्ध्नि विन्यस्य धन्यम् तन्वन् भूयः प्रभूतप्रणयविकसिताब्जेक्षणस्त्वेक्षमाणः। जघ्ने निघ्नेन विघ्नो बहुलबलबकध्वंसनाद्येन शोचत् विप्रानुक्रोशपाशैरसुविधृतिसुखस्यैकचक्राजनानाम्। तस्मै ते देव कुर्मः कुरुकुलपतये कर्मणा च प्रणामान्। किर्मीरम् दुर्मतीनाम् प्रथममथ च यो नर्मणा निर्ममाथ। निर्मृद्नन्नत्ययत्नम् विजरवरजरासन्धकायास्थिसन्धीन् युद्धे त्वम् स्वध्वरे वा पशुमिव दमयन् विष्णुपक्षद्विडीशम्। यावत् प्रत्यक्षभूतम् निखिलमखभुजम् तर्पयामासिथासौ तावत्या योजितृप्त्या किमु वद भगवन् राजसूयाश्वमेधे। क्ष्वेलाक्षीणाट्टहासम् तवरणमरिहन्नुद्गदोद्दामबाहो बह्वक्षौहीण्यनीकक्षपणसुनिपुणम् यस्य सर्वोत्तमस्य। शुश्रूषार्थम् चकर्थ स्वयमयमथ संवक्तुमानन्दतीर्थ श्रीमन्नामन् समर्थस्त्वमपि हि युवयोः पादपद्मम् प्रपद्ये। द्रुह्यन्तीम् हृद्रुहम् माम् द्रुतमनिलबलाद्रावयन्तीमविद्या निद्राम् विद्राव्य सद्यो रचनपटुमथापाद्यविद्यासमुद्र। वाग्देवी सा सुविद्या द्रविणदविदिता द्रौपदी रुद्रपत्न्यात् द्युद्रिक्ताद्रागभद्रा द्रहयतु दयिता पूर्वभीमाग्नया ते। याभ्याम् शुश्रूषुरासीः कुरुकुलजनने क्षत्रविप्रोदिताभ्याम् ब्रह्मभ्याम् बृंहिताभ्याम् चितिसुखवपुषा कृष्णनामास्पदाभ्याम् निर्भेदाभ्याम् विशेषाद्विवचनविषयाभ्यामुभाभ्याममूभ्याम् तुभ्यम् चक्षेमदेभ्यः सरसिजविलसल्लोचनेभ्यो नमोऽस्तु। गच्छन् सौगन्धिकार्थम् पथि स हनुमतः पुच्छमच्छस्य भीमः प्रोद्धर्तुम् नाशकत्सत्त्वमुरुवपुषा भीषयामास चेति। पूर्णज्ञानौजसोस्ते गुरुतमवपुषो श्रीमदानन्दतीर्थ क्रीडामात्रम् तदेतत्प्रमददसुधियाम् मोहकद्वेषभाजाम्। बह्वीः कोटीरटीकः कुटिलकटुमतेनुत्कटाटोपकोपान् द्राक्चत्वम् सत्वरत्वाच्छरणदगदया पोथयामासिथारीन्। उन्मथ्या तथ्यमिथ्या त्ववचनवचनानुत्पथस्थांस्तथान्यान् प्रायच्छस्व प्रियायै प्रियतमकुसुमं प्राणतस्मै नमस्ते। देहादुत्क्रामितानामधिपतिरसतामक्रमाद्वक्रबुद्धिः क्रुद्धः क्रोधैकवश्यः कृमिरिव मणिमान् दुष्कृती निष्क्रियार्थम् चक्रे भूचक्रमेत्यक्रकचमिव सतां चेतसः कष्टशास्त्रम् दुस्तर्कं चक्रपाणेर्गुणगणविरहं जीवतां चाधिकृत्य तद्दुष्प्रेक्षानुसारात् कतिपयकुनरैरादृतोऽन्यैर्विसृष्टो ब्रह्माहं निर्गुणोऽहं वितथमिदमिति ह्येष पाषण्डवादः। तद्युक्त्या भासजालप्रसरविशतरोद्दाहदक्षप्रमाण ज्वालामालाधरोऽग्निः पवनविजयते तेऽवतारस्तृतीयः। आक्रोशन्तो निराशा भयभरविवशस्वाशयाश्छिन्नदर्पा वाशन्तो देशनाशस्त्विति बत कुधियां नाशमाशादशाशु धावन्तो श्लीलशीला वितथ शपथ शापाशिवाः शान्तशौर्याः तद्व्याख्या सिंहनादे सपदि ददृशिरे मायि गोमायवस्ते। त्रिष्वप्येवावतारेष्वरिभिरपघृणं हिंसितो निर्विकारः सर्वज्ञः सर्वशक्तिः सकलगुणगणा पूर्णरूपप्रगल्भः स्वच्छस्वच्छन्दमृत्युः सुखयसि सुजनं देव किं चित्रमत्र त्राता यस्य त्रिधामा जगदुत वशगं किङ्कराः शङ्कराद्याः। उद्यन्मन्दस्मितश्री मृदुमधुमधुरालापपीयूषधारा पुरा सेकोपशान्ता सुखसुजनमनोलोचना पीयमानम् सन्द्रक्ष्ये सुन्दरं सन्दुहदिह महदानन्दमानन्दतीर्थ श्रीमद्वक्त्रेन्दुबिम्बं दुरितनुदुदितं नित्यदाहं कदानु। प्राचीना चीर्णपुण्योच्चयचतुरतराचारतश्चारुचित्तान् अत्युच्चां रोचयन्तीं श्रुतिचितवचनान् श्रावकांश्चोद्यचञ्चून् व्याख्यामुत्खातदुःखां चिरमुचितमहाचार्यचिन्तारतांस्ते चित्रां सच्छास्त्रकर्तश्चरणपरिचरान् श्रावयास्मांश्च किञ्चित्। पीठे रत्नोपकृप्ते रुचिररुचिमणिज्योतिषा सन्निषण्णम् ब्रह्माणं भाविनं त्वां ज्वलति निजपदे वैदिकाद्या हि विद्याः। सेवन्ते मूर्तिमत्यः सुचरितचरितं भाति गन्धर्वगीतम् प्रत्येकं देवसंसत्स्वपि तव भगवन्नर्तितद्योऽवधूषु। सानुक्रोशैरजस्रं जनिमृतिनिरयाद्यूर्मिमालाविलेऽस्मिन् संसाराब्धौ निमग्नान् शरणमशरणानिच्छतो वीक्ष्य जन्तून्। युष्माभिः प्रार्थितः सन् जलनिधिशयनः सत्यवत्यां महर्षेः व्यक्तश्चिन्मात्रमूर्तिर्न खलु भगवतः प्राकृतो जातु देहः। अस्तौ व्यस्तं समस्तश्रुतिगतमधमैरत्नपूगं यथान्धैः अर्थं लोकोपकृत्यै गुणगणनिलयः सूत्रयामास कृत्स्नम्। योऽसौ व्यासाभिधानस्तमहमहरहर्भक्तितस्त्वत्प्रसादात् सद्यो विद्योपलब्ध्यै गुरुतममगुरुं देवदेवं नमामि। आज्ञामन्यैरधार्यां शिरसि परिसरद्रश्मिकोटीरकोटौ कृष्णस्याक्लिष्टकर्मा दधदनुसरणादर्थितो देवसङ्घैः। भूमावागत्य भूमन्न सुकरमकरोर्ब्रह्मसूत्रस्य भाष्यम्। दुर्भाष्यम् व्यस्य दस्योर्मणिमत उदितम् वेदसद्युक्तिभिस्त्वम् भूत्वा क्षेत्रे विशुद्धे द्विजगणनिलये रूप्यपीठाभिधाने तत्रापि ब्रह्मजातिस्त्रिभुवनविशदे मध्यगेहाख्यगेहे पारिव्राज्याधिराजः पुनरपि बदरीम् प्राप्य कृष्णम् च नत्वा कृत्वा भाष्याणि सम्यग्व्यतनुत च भवान् भारतार्थप्रकाशम्। वन्दे तम् त्वा सुपूर्णप्रमतिमनुदिना सेवितम् देववृन्दैः वन्दे वन्दारुमीशे श्रियौत नियतम् श्रीमदानन्दतीर्थम्। वन्दे मन्दाकिनी सत्सरिदमलजलासेकसाधिक्यसङ्गम् वन्देऽहम् देवभक्त्या भवभयदहनम् सज्जनान्मोदयन्तम्। सुब्रह्मण्याख्यसूरेः सुत इति सुभृशम् केशवानन्दतीर्थ श्रीमत्पादाब्जभक्तस्तुतिमकृतहरेर्वायुदेवस्य चास्य तत्पादार्चादरेण ग्रथितपदलसन्मालया त्वेतया ये सम्राध्या मूनमन्ति प्रततमतिगुणा मुक्तिमेते व्रजन्ति। पान्त्वस्मान् पुरुहूतवैरिबलवन्मातङ्गमाद्यद्घटा कुम्भोच्चाद्रिविपाटनाधिकपटुप्रत्येकवज्रायिताः श्रीमत्कण्ठीरवास्य प्रततसुनखरादारितारातिदूर प्रध्वस्तध्वान्तशान्तप्रविततमनसा भावितानाकिवृन्दैः लक्ष्मीकान्तसमन्ततो विकलयन्नैवेशितुस्ते समम्। पश्याम्युत्तमवस्तु दूरतरतोपास्तम् रसो योष्टमः यद्रोषोत्करदक्षनेत्रकुटिलप्रान्तोत्थिताग्निस्फुरत् खद्योतोपमविस्फुलिङ्गभसिता ब्रह्मेश शक्रोत्कराः। इति श्रीत्रिविक्रमपण्डिताचार्यविरचिता श्रीहरिवायुस्तुतिः।